अग्नेर्मन्वे प्रथमस्यात्मजे तदान्वाञ्जन्यस्य बहुलाय विन्दते विशो विष प्रविशां समीमहे सनो मुञ्चस्वं हसः नमस्ते गारवत्याय नमस्ते दक्षिणाग्नये नमः हनीयाय महावेद्ये नमो नमः अन्यत्रयोपाध्याय ब्रह्मस्वरूपिणे सनगापवर्गदास्त्रे जयज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्दानन्दकेशव कृष्ण विष्णु श्रीकेशवभ्यं विश्वात्मने नमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम यत्करोमि यदस्नामि यज्जहोमि यदामि यत्तपस्यामि भगवन् तत्करोमि तदर्पणम् ब्रह्मार्पणम् ब्रह्मवे ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव वेद गन्तव्यम् ब्रह्मकर्मसमाधिना मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् जनार्दन यद्वदन्तमया देव परिपूर्णम् तदस्तु मे कायचित्तानुशेषाणि तपः कर्मात्मकानि वै यानि तेषामशेषाणाम् कृष्णानुस्मरणम् परम् श्रीकृष्ण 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 यज्ञेश्वराय नमः श्रीयोगलक्ष्मीनायिका समेत श्री भागवत